ब्रह्मदंड प्रतीका नाम विद्युत्चलित वच्चसाम स्मरण राघव विव्यथे नाम विव्यते राक्षसेश्वरः सकांचनमयं दिव्यं आश्रित्य परमासनं विप्रेक्षमानो रक्षांसि रावणो वाक्यमब्रवीत् सर्वं तत्कलुमे मोघं यत् तप्तं परमं तपः समानो महेन्द्रेण मानुषेण विनिर्जितः इदं तद्ब्रह्मणो घोरं वाक्यं मामभ्युपस्थितं मानुषेभ्यो विजानीहि भयं त्वमिति तत्तथा देवदानगन्धर्वै यक्षराक्षसपन्नगैः अवध्य त्वं मया प्रोक्तं मानुषेभ्यो न याचितं तामिमं मानुषं मन्ये रामं दशरथात्मजम् इक्ष्वाकुकुलजातेन अनरन् अनरण्येन यत्पुरा उत्पत्स्यतिः स मद्वंशं वंश राक्षसाधम

ीता महाभागा भ्राता जनकनन्दिनी उमानन्दीश्वरश्चापि रम्भावनकन्यका यथोक्ता यथोक्तास्तं मया प्राप्तं न मिथ्या ऋषिभाषितम् एतदेव समागम्य यत्नं कर्तुमिहार्हव राक्षसाश्चापि तिष्ठन्तु

ज्ञात्वा रक्षो भीमबला मादिते आदिदेश महाबल द्वारेषु यत्न क्रीयताम प्राकारच्छादिद्यताम निद्रावशम समाविष्टः कुंभकर्णो निबोद्यताम सुखं अश्वपति निश्चिंतः कामोपहत चेतनः नव सप्त दश दशाष्टौ च अमासां स्वपिति राक्षसः मंत्रं कृत्वा प्रसुप्तो यम् इतस्तु नवमेहनी तत बोदयतक्षिप्रं कुंभकर्णं महाबलं सहिसंके महाबाहुः ककुदं सर्व रक्षसां वानरान राजपुत्रौ च क्षिप्रमेव हनिष्यति एष केतुः परं संख्ये मुख्यो वै सर्व रक्षसां कुंभकर्णः सदा शेते मूढो ग्राम्य मुखे ग्राम्य सुखे रतः रामेण अभिनिरस्तस्य सुदारुणे भविष्य न मे शोक कुंभकर्णे विबोधि किंकम्य तेन शक्रतुल्य शक्रतु्यबल नि ईदृशे व्यसने घोरे यौ ना कल्पते ते तो तद्वनम शुवा राक्षसेन्द्र राक्षसा जघ्नु परम संभ्राता कुंभकर्ण निवेशनम तेरा वन सोणितोजना गंधम माल्यम तां प्रविश्य महात्मा द्वारं सर्वतो योजनाय तां कुम्भकर्णगुहां रम्यां पुष्पगन्धप्रवाहिनीं अनिश्वासात् अवदूता महाबला प्रतिष्टमान कुश्रेण यत्नात् प्रविवि स्वर्ग विदुर्गो हम ताम प्रविश्य कुहाम रम्याम रत्नकांचन कुट्टीbam दद्रशूर्णेहृतव्य याग्रह शयानं भीमविक्रमं తేతుతం వికృతం సుక్తం వికీర్ణమివ పర్వతం కుంభకర్ణం మహానిద్రం సమేత ప్రత్యోధయన్ ఊర్ధ్వలోచిత

ततश्चक्रुर्महात्मानः कुम्भकर्णस्य चा चागतः भूतानां मेरुसङ्काशं राशिं परमतर्पणं मृगाणां महिषाणां च वराहाणां च संयतान् चक्रुर्नैरुतशार्दूला राशिमन्नस्य चाद्भुतं ततशोणितकुम्भांश मासानि विविधानि च पुरस्तात्कुम्भकर्णस्य चक्रुस्त्रिदशत्रव लिलिपुश्च पराध्येन चन्दनेन परन्तपं दिव्यैराश्वसयामासु माल्यैर्गन्धैश्च गन्दिभिः धूपा गन्धाश्चुवश्च परन्तमं जलदायिव चाने

भकर्णविबोधार्थं चक्रुस्ते विपुलं स्वरं स शङ्कमेरी पनवनादं सा स्फोटितश्वे ललितसिंहनादं विश् निशो द्रवन्तस्त्रिवित्रिदिवं निकिरन्तः श्रुत्वा निहङ्गा सहसा निपेतुः यदा वृष वृषातैर्निनदैर्महात्मा न कुम्भकर्णो बुबुदे प्रसुप्तः ततो भृषुण्डीर्

ततः परिहिता गाढं राक्षसा भीम विक्रमाः मृदङ्ग पव पणवान गना दश युगपत् पर्यवारय नीलाञ्जनछयाकारं ते तु तं प्रत्यबोधयन् अभिघ्नन्तो तद नदन्तश्च न च सुम्बुबुधे तदा यदा चैनं न शु शोकुस्ते प्रतिबोधयितुं तदा ततो गुरुवरं यत्नं दारुणं समुपाक्रमन् आश्वानुष्टान् खरा नागान् जग्नुर्दण्डकुशाङ्कुशैः बेरी शंख मृदंगाश सर्व प्राणरवादय निजग्नुश्चा गात्री महाकाष्ट कंटक uh, मुद, मुद्गर uh, मुसलैश्चाप्राण सुद्यत तेन नादेन uh, सपर्व

एतमप्यतिदिद्रस्तु यदा नैव प्रबुध्यत शापस्य वशमापन्नस्ततः क्रुद्धा निशाचराः ततः कोपसमा समाविष्टा सर्वे भीमपराक्रमाः तद्रक्षो बोधयिष्यन्तश्चक्रुरन्ते पराक्रमम् अन्ये भीरि बेरि समा जग् जग्नुरन्ये चक्रुर्महास्वनम्

रज्जु बंधन बद्ध बद्धा भी शतग्री विश्व सर्वश वद्यमानो महाकायो न प्राबुद्यत राक्षस वानराणां सहस्रम च शरीरेस्य प्रदावितं कुंभकर्णस्तदा बुद्ध्वा स्पर्शं परमबुध्यत सपाद्यमानैर् गिरिशृङ्ग वृक्षै अचिन्तयस्तान् विपुलान् प्रहारान् निद्राक्षयाच्छुभयपीडितश्च विजृम्बमाना सहसोत्पपात स नागभोगच्छल शृङ्गकल्पौ वि विक्षिप्य बाहु जितवज्रसारौ વિવૃત્ય વત્ર વડવાયુ વડવાયુ બડવાયુકાબ નિષાચરોસૌ નિતમ વિકૃતમ જુજ્રુ જજૃે

युगांते सर्वभूतानि कालस्येव निदक्षतः तस्याग्निदीप्त सदृशे विद्युत् सदृश वर्चसि ददृश महाग्रहो ततस्वदर्शयन् सर्वान् बक्षयां भक्ष्यांश विविधान् बहून् वराहान् बभक्षत्स महाबल आदत् आदुभुक्षितो समांसं क्षोणितम् तृषितोपि मेधकुम्भाश मद्याश पपौ पपौ शकरिपुस्तताम् ततस्तृप्त इति ज्ञात्वा समुत्पेतु निशाचराः शिरोभिश्च प्रणभ्यैनम् सर्वत पर्यवरायन निद्रा विशदने स्थल त्रस्तु कालुपीकृत लोचनः चारयन सर्वतो दृष्टिम तानुवाच निशाचरान सर्वान साध्वयामास नैरुतान नैरुतस्स शबहं बोधनाद विस्मितस्स शापि राक्षसानि दम

एवं ब्रुवाणं संरब्धं कुम्भकर्णमरिन्दम यूपाक्षसचिवो राज्ञः कृताञ्जलिरं भाषत ननो देवकृतं कृतं किञ्चित् भयमस्ति कदाचन मानुषान्नो भयं राजन्तु मूलं

निहतश्चाक्षः सानुयात्र सुख सकुञ्जरः सुक, स्वयं रक्षोति पश्चापि पौलस्त्यो देवकण्टकः व्रजेति संयुगे मुक्तो रामेण वर्चसा यन्न देवै कृतो राजा नापि दैत्यैर्न ना दानवैः कृतः इह रामेण विमुक्तप्राणसंशयात् ूपाक्षवच श्रुत्वा भ्रातुं कुम्भकर्णो निवृत्ताक्षो यूपाक्षमिदमब्रवीत् सर्वमद्यैव यूपाक्ष हरिसैन्यं स लक्ष्मणं राघवं चरणे जित्वा ततो द्रक्ष्यामि रावणं राक्षसां सर्पयिष्यामि हरीना मांस शोनितहि स्वयं पास्यामि शोनितम् ततः तत्त्वाक्यं ब्रुवतो निशम्य सगर्वितम् रोष्य विवृद्दे दोष्य विवृद्दर्दोषम् महोदरो नैतभ्योध मुख्य कृताजलिवाक्यद बबाषे रावण से वच श्रुवा गुणदोषो विमृश्य च पश्चादी महाबाहो शत्रुन्युदि विजिष्यसी महोदर वच श्रुवा तेज सम्प्रतस्ते भीमाक्षं भीमरूप पराक्रमं राक्षसास्त्व त्वरिता जग्मुर् दशग्रीवनिवेशनं निवेशनं ते दशग्रीवमासीनं परमासने ऊचुर् ऊचु बद्धांजलि पुटा सर्वे एव निशाचरः कुंभकर्ण प्रबुद्धो सौब्रातते राक्षसेश्वर कथं तत्रैव निर्यातु द RxSwiftे तमिहागतं रावणस्वप्रवी दृष्ट्वो दृष्टो राक्षसान्स्तदानुपस्थितान् द्रष्टुमेना येनमिहेच्छामि यथा न्याय च पूज्यता तथे ते सर्वे पुनरागम्य राक्षसा कुंभकर्णमीद वाक्यम ऊचूरावन चोदिता द्रष्टुम ताम कांक्षते राजा सर्वराक्षस पुंगव गमने क्रियता बुद्धि भ्रातरम संप्रहर्षत संप्रहर्षत कुम्भकर्णस्तु दुर्दशो भ्रातुराज्ञाय शासनं ततेत्युक्त्वा महावीर्यः शयनादुत्पपातः प्रक्षाल्यवदनं हृष्टः स्नातः परमहर्षितः पिपासु त्वरयामास पानं बलस बलसमी समीरणम् ततस्ते त्वरितास्तत्र राक्षस रावणाज्ञय मध्यम भक्ष्यांश विविधान क्षिप्रमेवोपहारयन पीत्वा घट सहस्रे द्वे गमनायोपचक्रमे ईषत् समुत्कटो मत्तस्तेजो बल कुंभकर्णो बभौ ृष्टः कालान्तकयोपमः भ्रातुः स भवनं गच्छन् रक्षोबलसमन्वितः कुम्भकर्णपदन्यासैरकम्पयत मेदिनीं कुम्भकर्ण तदन् पदन्यासैरकम्पयत मेदिनीं स राजमार्गं वपुषा प्रकाश प्रकाशयन् सहस्र रश्मिर् धरनींशु जगाज त्राजलिमा तत्रांज, तत्रांज शतक्रतुर्गेहिव स्वयंभुव राज वनौकसस्ते सहसा बहिस्थिता दृष्ट्वा प्रमेय गिरीशृगकल्पम वितत्र सुस्ते सहब्युत पालेहि केचिद् रन्यम शरनम स्मराम व्रजन्ति केचिद् वय वयतिता वय दि, पतंति केचिद् केचिद्धिशश्च वयतिता पतंति केचिद् वयता बुविशेरते स्म तमद्री तमद्री श्रिंगप्रतिमं किरीटिनि अस्पुष मादित्य मिवात्म तेजस वनौकस प्रेक्ष्य विवृद्धम भयादिता दुद्रु विरे दुद्रु विरे यतस्ततह इत्यादि श्रीमद् रामायनी वाल्मिकीय आदिकાવ्ये युद्धकाण्डे षष्ठितमः सर्वः